विस्तरेणात्मनो योगम् विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। विस्तरेण आत्मनः योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिः हि शृण्वतः न अस्ति मे अमृतम्। विस्तरेणात्मनो योगम् विस्तरेणात्मनो योगम् विभूतिं च जनार्दन। विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। विस्तरेणात्मनो योगं विभूतिं च जनार्दन। भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे।